ओम श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिरहर्दिवन्तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तूर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य भ्वादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र ऊनचत्वारिंशः पाठः अथवा 29 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र आदौ तावत् द्विर्वचने ची इति सूत्रस्थः विचारः अस्माभिः पठितः। यद्यपि विगतपाठे एव द्विर्वचने ची इत्यस्य सूत्रस्य आरम्भः अस्माभिः कृतः, गतपाठे तस्य सूत्रस्य दलप्रयोजनानि अस्माभिः व्याख्यायां चर्चितानि। तत्र सर्वादौ द्वित्वनिमित्ते इति कुतः उच्यते? तत्र द्विर्वचने इत्यनेन द्वित्वनिमित्ते इति अर्थः कुतः गृह्यते इति चेत् दुद्यूषति इत्यादीनां सिद्धिः यथा स्यात् तदर्थं। तत्र उक्तं दिवधातोः सनि द्वित्वात् परत्वात् ऊढीकृते द्वित्वात् प्राग् यण भवत्येव। तत्र आदौ द्वित्वं न भवति परन्तु यण एव भवति, एवं खलु। तथा च द्यु इत्यस्य द्वित्वे दुद्यूषति इति सिद्ध्यति। द्वित्वे कर्तव्ये यणः निषेधे तु दिद्यूषति इति अभ्यासे इकारः एव श्रूयेत। अपेक्षितस्तु उकारः, अपेक्षितश्च उकारः इति अयं विषयः चर्चितः। तदनन्तरं अचि इति कुतः उच्यते इति उक्तं। तत्र जे घ्रियते इति उदाहृतं। नाम ग्रहाधातोः यङि द्वित्वात् प्राक् ईघ्रात्मोः इति ईकारादेशः न निषिध्यते। नाम तत्र द्वित्वात् पूर्वम् ईकारादेशः भवत्येव ईघ्रात्मोः इत्यनेन। तत्र कारणमपि उक्तम्। ईत्वस्य द्वित्वनिमित्त यङ्निमित्तकत्वेपि द्वित्वनिमित्ताज्निमित्तकत्वाभावात् इति। ततः असूषुपत् इति प्रत्युदाहृतम्। अचः इति अनुवृत्त्या यत् पदं स्वीकृतं तत् कुतः स्वीकृतं, तस्य प्रयोजनं दर्शयता ग्रन्थकारेण, नाम व्याख्याग्रन्थकारेण अथवा व्याख्याकारेण उक्तञ्च। इह स्वापेश्चङि द्वित्वात् प्राक् नाम स्वापेः चङि नाम स्वापि इति धातोः णिजन्तात् धातोः चङ् परतः यदा भवति तदा द्वित्वात् पूर्वं स्वापेश्चङि इति वकारस्य नाम स्वापेश्चङि इति सूत्रेण वकारस्य सम्प्रसारणं न निषिध्यते। कुतः? तस्य अजादेशत्वाभावात् इत्युक्तम्। ततश्च कृते सम्प्रसारणे सुप् इत्यस्य द्वित्वे अभ्यासे च उकारस्य श्रवणं भवत्येव इति पठितम्। यदि नाम तत्र सम्प्रसारणस्य निषेधः स्यात् तर्हि तु स्वप् इत्यस्य द्वित्वे सति अभ्यासे उकारस्य श्रवणं न स्यात्। अतः अचः इत्युक्तम्। तदिदं विस्तरेण पठितं। तदनन्तरं कृ कृ ए इत्यवस्थायां द्विर्वचने च इत्यनेन आदौ तत्र द्वित्वस्य विधानेन ततः अभ्यासे यः ऋवर्णः तस्य अत्वविधानार्थं सूत्रम् अग्रे पठितम् उरुत् इति। उरुत् इत्यस्य च सूत्रस्य अर्थः अस्माभिः दृष्टः। अभ्यासऋवर्णस्यात् स्यात् प्रत्यये परे। नाम अभ्यासऋवर्णः यः तस्य अदादेशः भवति यदा प्रत्ययः परतः भवति तदा इति सूत्रस्य अस्य अर्थः दृष्टः। रपरत्वे सति कर् नाम रपरत्वे अत्वे सति अथवा ऋ इति वर्णस्य रपरे अकारादेशे सति अर्थात् अर् इति
आदेशे सति तत्र करकृ ए इत्यवस्थायां तत्र अग्रिमं कार्यम् अस्माभिः वक्तव्यम् अस्ति, परन्तु ततः पूर्वमेव तत्र उरुत् इत्यत्र कश्चन विशेषः उच्यमानः आसीत् अस्ति च। नाम तत्र प्रत्यये परे इति अङ्गात् क्षिप्तः अर्थः यः सम्भवति तमर्थं पुरस्कृत्य तत्र प्रत्यये परे इति कुतः उच्यते इति तत्र पृष्टम् इति चेत् तस्य प्रयोजनं नाम प्रत्यये परे नाम प्रत्ययपरकत्वकथनं तु अचः परस्मिन् पूर्वविधौ इत्यस्य प्रवृत्तिः भवतु इति प्रयोजनपरकम्। यतोहि अचः परस्मिन् पूर्वविधौ इत्यस्य प्रवृत्त्या तत्र स्थानिवद्भावेन प्रत्ययपरकत्वे सति एवं किल नाम प्रत्यये परतः सति परनिमित्तः अजादेशः स्थानिवत् स्यात् स्थानिभूतात् अचः पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये इत्यस्य प्रवृत्तिः यथा स्यात्। यतोहि अचः परस्मिन् पूर्वविधौ इत्यनेन स्थानिवद्भावः यदि वव्रश्च इत्यत्र कर्तव्यः एवं खलु रेफस्य ऋवर्णस्य रेफः इति सम्प्रसारणं भवति एवं खलु अजादेशः सः अजादेशः स्थानिवद्भावं यदि प्राप्नोति तर्हि तत्र तन्नाम वस्तुतः ऋ इति वर्णस्य स्थाने अजादेशः क्रियते एवं किल। सः अजादेशः नाम उरुत् इत्यनेन अच् इति आदेशः क्रियते। मूलतः व्रश्च इत्यत्र रेफः भवति, रेफस्य स्थाने खलु ऋ इति सम्प्रसारणवर्णः क्रियते, इग् यणः सम्प्रसारणम् एवं वक्तव्यम् एवं किल। तर्हि तस्य ऋवर्णस्य स्थाने अर् इति भवति एवं खलु। इदानीं नाम तदेव हलादिशेषः इत्यादिकं पुनः कृत्वा सर्वमपि वव्रश्च इति सिद्ध्यति। तर्हि अत्र तदेव नाम अभ्यासस्य सम्प्रसारणं प्राप्तं भवति पुनः केन वचिस्वपि यजादीनां गृहीत्या वैव्यधिवष्टि इत्यनेन वचिस्वपि यजादीनाङ्किति इत्यनेन। तर्हि तत्सम्प्रसारणम् अत्र निषिद्धं भवति यदा तत्र स्थानिवद्भावेन नाम अकारः यः अजादेशः विहितः सः स्थानिवद्भावेन ऋवर्णस्य धर्मं यदा प्राप्नोति ततः सम्प्रसारणे परे सम्प्रसारणं न भवति इति अयं विषयः तु पठनीयः अस्ति। गते पाठे तु नैव अयं विषयोऽपि पठित एव गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः पश्यामः पुनः। तत्र वव्रश्च इति रूपं साधितं किल, तत्र कथयति वव्रश्च इति रूपम् अनन्तरं कथयति अत्र अभ्यासऋवर्णस्य रेफस्थानिकस्य सम्प्रसारणस्य च उरुदत्वसम्पन्नः अकारः भवति एवं किल। तस्य अचः परस्मिन् इति स्थानिवत्वेन सम्प्रसारणतया तस्मिन् परे वकारस्य न सम्प्रसारणे सम्प्रसारणमिति निषेधः न सम्प्रसारणमिति स्थितिः। नाम सम्प्रसारणवर्णः यदा परतः लभ्यते तदा वकारस्य स्थाने उ इति सम्प्रसारणत्वेन वर्णः न प्राप्तः भवति। नाम अचः परस्मिन् पूर्वविधौ इति सूत्रद्वारा अल्विधापि स्थानिवद्भावः भवति इति यदुच्यते तस्य प्रयोजनमत्र भवति। अतः अल्विधावपि स्थानिवद्भावद्वारा प्रकृते कृतः यः अदादेशः सः ऋधर्मम् अर्थात् सम्प्रसारणरूपः यः ऋवर्णः वर्तते, यः रेफस्य स्थाने आगतः तद्धर्मं लभते। तद्धर्मं लब्ध्वा पुनः नाम ऋधर्मं लभते पुनः नाम तत् स्वयं सम्प्रसारणत्वं प्राप्नोति। अकारादेशः यः कृतः भवति उरुत् इत्यनेन रपरसन् सम्यक्। तर्हि सम्प्रसारणं पुनः न भवति। कुतः?
यतोहि तत्र न सम्प्रसारणे सम्प्रसारणमिति निषेधः उच्यते। न सम्प्रसारणे सम्प्रसारणमिति अयं विषयः अस्माभिः शब्दाधिकारे चर्चितः वर्तते। इज्ञणः सम्प्रसारणम् इत्यपि तत्र चर्चितं वर्तते। सम्यक् एतावान् विषयः तत्र अस्माभिः गते पाठे पठितः। अयञ्च भुवादिप्रकरणस्यास्य अस्माकं क्रमे तत्र ऊनचत्वारिंशत्तमः पाठः अथवा 39 पाठः प्रवृत्तः। अधुना तावत् भुवादिप्रकरणस्यास्य अस्माकं क्रमे 40 पाठस्य आरम्भः भवति। 40 अस्मिन् पाठे तत्र अग्रे अस्माभिः पठनीयं वर्तते। नाम तदेव उरत् इत्यत्र प्रत्यये किमिति यदुच्यमानं वर्तते तद्विषये एव द्वित्राः पङ्क्तयः इतोपि व्याख्यायां पठनीयाः वर्तन्ते, ताः अनुसरामः। तत्र कथयति उरुत् इत्यत्र प्रत्यये परतः इत्युक्तौ तु, नाम तत्र प्रत्यये परतः इति यदि नोच्येत, एवं खलु, सम्प्रसारणभूतऋकारस्थानिकस्य, एवं किल, नाम सम्प्रसारणभूतः कः? ऋवर्णः। सम्प्रसारणभूतऋकारस्थानिकस्य अकारस्य सम्प्रसारणभूतः यः ऋवर्णः कस्य स्थाने विहितः? व्रश्च इति धातोः यः रेफः तस्य स्थाने विधीयते, एवं खलु। ऋकारस्थानिकस्य अकारस्य परनिमित्तकत्वाभावेन, एवं खलु, नाम यः अकारः वर्तते तस्य परनिमित्तकत्वं न स्यात्, परनिमित्तकत्वाभावः स्यात्। परनिमित्तकत्वं यदि न स्यात् तर्हि अचः परस्मिन् पूर्वविधौ इति न प्रवर्तेत इति भावः। तदेव कथयति परनिमित्तकत्वाभावेन स्थानिवत्वाप्रसक्तेः, नाम स्थानिवद्भावस्य तत्र प्रसक्तिरेव न स्यात्, अप्रसक्तिः स्यात्। स्थानिवत्वाप्रसक्तेः सम्प्रसारणत्वाभावात्, एवं खलु, सम्प्रसारणत्वाभावात् नाम तस्मिन् सम्प्रसारणधर्मस्य प्रवेशः न स्यात्। कस्मिन्? अर इत्येतस्मिन्। कथयति तस्मिन् परे न सम्प्रसारणे सम्प्रसारणम् इति निषेधो न स्यात् इति भावः, एवं किल। न सम्प्रसारणे सम्प्रसारणम् इति निषेधस्य अत्र प्रवृत्तिः न स्यात्। प्रवृत्तिः यदि न स्यात् तर्हि वव्रश्च इति यद्रूपं सिद्धं तत्र वव्रश्च इत्यत्र यः वकारः अस्ति तस्य स्थाने अपि सम्प्रसारणं भवेत्, उकारः वचिसुबीजजादिनाङ्किति, एवं किल। यदि निषेधः न स्यात् तर्हि उ अव्रश्च, सम्प्रसारणाच्च पूर्वरूपम् उव्रश्च, उव्रश्च इति अनिष्टं रूपं स्यात्। अतः तदिदम् अनिष्टं रूपं यथा न स्यात् तदर्थं तत्र प्रत्यये परे, नाम अङ्गाक्षिप्तः प्रत्ययः अत्र विशेषेण उच्यते, सूत्रार्थः विशेषेण अत्र उत्पाद्यते अथवा उपपन्नः भवति। अतः प्रकृते अचः परस्मिन् पूर्वविधौ इत्यस्यापि सूत्रां प्रवृत्तिः भवति, तस्य प्रवृत्तौ सत्यां तत्र अनिष्टं सम्प्रसारणं वकारस्य स्थाने उरूपं न भवति, नाम उ इति रूपेण न प्रवर्तते, सः वकारः तथैव तिष्ठति इति भावः। सम्यक् अग्रे कथयति एवञ्च क कृ ए इति स्थिते, एवं किल। यतोहि क कृ ए इति स्थितिः, नाम एषा स्थितिः लब्धा, यतोहि तदेव उरुत् इत्यनेन अभ्यासस्य ऋवर्णस्य स्थाने अदादेशः कृतः खलु, स च रपरसन् प्रवृत्तः खलु, वा न वा। अतः एवं च क कृ ए, क्षन्तव्यम्, एवञ्च क कृ ए इति स्थितिः, नाम एषा स्थितिः लब्धा भवति।
ऋस्थाने अर् हलादिशेषः क कृ ए इति स्थितिः लभ्यते। एवञ्च क कृ इत्यत्र यः प्रथमः क इति श्रूयते तस्य ककारस्य स्थाने चकारः आगमिष्यति इति तु वयं जानीमः, यतोहि ततः परमेव एधाञ्चक्रे इत्यस्य रूपस्य सिद्धिः भवितुम् अर्हति। सम्यक्। ततः च कृ ए इत्यवस्थायां सूत्रमत्र एकम् आरभ्यते। नाम एधाञ्चक्रे इति खलु अपेक्षितम्, एतावता तु क कृ ए इत्येव आगतं वर्तते नाम तत्र एधाम् इत्यपि योजनीयं, परन्तु तत्र अग्रिमायाः प्रक्रियायाः निर्वाहाय अत्र पुनः सूत्रमेकम् उच्यमानं वर्तते। तच्च वर्तते एवं। सूत्रं वर्तते कुहोश्चुः इति। तत्र कुहोः इति एकं पदं भवति, षष्ठी विभक्तेः द्विवचनान्तम् इदं पदं भवति। चुः इति तु प्रथमा विभक्तेः एकवचनान्तं भवति चु इति शब्दस्य। नाम उदित् अस्ति अयम्, अतः तत्र उदित्वात् प्रकृते चु इत्यनेन चवर्गस्य ग्रहणं भवति इति भावः। सम्यक्। कुहोः इत्यत्र तु कुः इत्यनयोः द्वन्द्वात् षष्ठी द्विवचनम् इति व्याख्याता कथयन्नस्ति। एवं किल, स्वयं विग्रहं स्पष्टीकुर्वन्नस्ति। कुच हच अथवा कुश्च हच नाम अत्र कवर्गः हकारवर्णश्च विवक्षितः इति भावः। एवं किल, अग्रे कथयति अत्र लोपोऽभ्यासस्य इत्यतः अभ्यासस्य इत्यनुवर्तते, तस्मात् सूत्रात् अभ्यासस्य इत्यस्य अनुवृत्तिः भवति। तदाह अभ्यासस्य इति मूले पश्यामः। अभ्यासेति मूले सूत्रार्थं पश्यामः। तत्र उक्तं यत् अभ्यासकवर्गहकारयोः चवर्गादेशः स्यात्। चुः इति प्रथमान्तं विधीयमानमित्युक्तं खलु, तद् तत्र तन्नाम विधीयमानं चवर्गः सः। सम्यक्। अग्रे उच्यते यद्यपि स्थानिनां कवर्गीयाणां हकारस्य च षट्त्वात्। एवं खलु, स्थानिनः कति सन्ति? षट् सन्ति आहत्य। एवं किल, यथा कुहोः इत्युक्तं, तर्हि तत्र कु इति तु कवर्गः, ह इति च व्यञ्जनं पृथक्, षट् सन्ति। तदेव कथयति हकारस्य षट्त्वात् चवर्गीयाणां पञ्चत्वात्। चवर्गीयास्तु पञ्च एव भवन्ति, चूचु च छ ज झ ञ। एवं खलु, पञ्चत्वात् न यथासङ्ख्यम् इति। यथासङ्ख्यनियमः अत्र न प्रवर्तते इति भावः। यथासङ्ख्यमनुदेशसमानाम् इति न प्रवर्तते। एवं किल, यदि तु हकारः न भविष्यत्, कोश्चुः इति सूत्रम् अभविष्यत्, कुहोश्चुः इत्यस्य अपेक्षया कोश्चुः इति स्यात्, तदा तु यथासङ्ख्यनियमस्य प्रवृत्तिः भवितुम् अर्हति स्म एव। नाम तदा तु यथासङ्ख्यमनुदेशसमानाम् इत्यस्य प्रवृत्तिः अत्र भवति स्म एव। यथासङ्ख्यनियमश्च अस्माभिः विस्तरेण पूर्वं पठितः। एवं किल, कथयति नापि स्थानतः आन्तर्यम् इति। नाम अत्र स्थानतः आन्तर्यं पुरस्कृत्यापि अस्य वर्णस्य स्थाने अयम् आदेशः, अस्य कवर्गे विद्यमानस्य अस्य वर्णस्य स्थाने अथवा हकारस्य स्थाने चवर्गात् अयं वर्णः अथवा अयं चवर्गः तस्य स्थाने, अयं चवर्गवर्णः तस्य स्थाने आदेशत्वेन
भवति इति स्थानतः अपि सामीप्यम् अत्र निर्णेतुं न शक्नुमः। कुतः कथयति? कण्ठतालौ स्थानभेदात्। कुहोः इत्यत्र कु इति कवर्गः वर्तते, हकारश्च वर्तते। अनयोः द्वयोस्तु तदेव न अकुः विसर्जनीयानां कण्ठः इत्यनेन कण्ठ इति उच्चारणस्थानम् अनयोः ज्ञायते, नाम कवर्गहकारयोः। तत्रैव नाम तत्र यः तु वर्तते चवर्गः, सः तु कण्ठस्थानवान् नास्ति, सः तु तालुस्थानवान् अस्ति। तस्य उच्चारणस्थानं तालु वर्तते। अतः प्रकृतिस्थानतः आन्तर्यं नाम सादृश्यं निर्णेतुं नैव शक्यम् इति भावः। एवं किल कथयति? आभ्यन्तरप्रथमसाम्यं तु कवर्गचवर्गयोः अविशिष्टम्। एवं किल? आभ्यन्तरप्रथमसाम्यमादाय अत्र यदि अस्य वर्णस्य स्थाने अयं वर्णः आगच्छेत् इति केनापि कथ्येत, तर्हि तत्साम्यं तु कवर्गचवर्गयोः अविशेषेण खलु प्रवर्तते, वा न वा? कवर्गः चवर्गः च उभयोः अपि स्पृष्टम् इति अथवा स्पृष्टः इति आभ्यन्तरप्रयत्नः भवति। कथयति? हकारचवर्गयोस्तु नास्ति एव तत्। एवं खलु? नाम हकारचवर्गयोः मध्ये तु आभ्यन्तरप्रयत्नसाम्यमपि नास्ति। यतोहि षषसाः ऊष्मणं विवृतं स्वराणां च, तस्य तु आभ्यन्तरप्रयत्नः विवृतः। किञ्च अयं यः वर्तते चवर्गः, सः तु स्पृष्टप्रयत्नवान् वर्तते। अतः तत्रापि आभ्यन्तरप्रयत्नसाम्यमादाय निर्णयः कर्तुं न शक्यते। अनेन सह आभ्यन्तरप्रयत्नसाम्यं भवति, अतः अस्य एव तस्य स्थाने अमुकस्य चवर्गस्य एव तस्य स्थाने प्रवृत्ति नाम हकारस्य स्थाने आदेशः भवति इत्यपि वक्तुं न शक्नुमः। एवं खलु कथयति? अतो बाह्यप्रयत्नतः एव आन्तर्यम् इह व्यवस्थापकम् आश्रयणीयम्। एवं खलु? तर्हि बाह्यप्रयत्नाः एव अत्र ग्राह्याः। नाम कवर्गस्य स्थाने स एव चवर्गवर्णः आदेशत्वेन भविष्यति, येन तत्र यस्य कवर्गस्य बाह्यप्रयत्नानां साम्यं येन चवर्गे विद्यमानेन वर्णेन सह भवति इति। एवं खलु? अग्रे कथयति? अतः बाह्यप्रयत्नतः एव आन्तर्यम् इह व्यवस्थापकम् आश्रयणीयम् इति उक्तमेव। कथयति? तत्र इदानीं क्रमशः कथयति, क्रमशः एकैकस्यापि स्पष्टीकरणमत्र करिष्यति। नाम कवर्गे विद्यमानस्य तत्तद्वर्णस्य स्थाने चवर्गे विद्यमानः कः वर्णः आदेशत्वेन अत्र आगच्छेत् इत्येतस्मिन् विषये तत्र बाह्यप्रयत्नान् पुरस्कृत्य विमर्शः व्याख्यात्रा अग्रे क्रियमाणः वर्तते। सम्यक्। एवमेव हकारस्य स्थाने अपि कः चवर्गवर्णः आगच्छेत् इत्येतस्मिन् विषये अपि वक्ष्यते। एवं खलु? वयं च क्व स्मः तदपि न विस्मर्तव्यं। वयं च एधां क कृ ए इत्यस्याम् अवस्थायां स्मः। तत्रापि क इति यः वर्तते तस्य स्थाने चकारः आगमिष्यति इति वयं जानीमः, एधां च कृ ए इति। परन्तु कुहोश्चुः इत्यस्य प्रवृत्त्या कथं चकारः एव आगच्छति? नाम चवर्गवर्णे चवर्गे चवर्गवर्णाः ये सन्ति तेभ्यः वर्णेभ्यः कथमत्र चकारः एव आगच्छति इत्येतस्मिन् विषये तु अस्माभिः द्रष्टव्यम् अस्ति। एवं खलु? कथयति? तत्र प्रथमस्य
प्रथमः एव च वर्गीयः भवति। एवं किल? कथं कथयति? अघोषश्वासविवाराल्पप्राणप्रयत्नसाम्यात्। नाम ककारः अस्ति, सः अघोषः अस्ति, श्वासः अस्ति, विवारः अस्ति, अल्पप्राणश्च वर्तते। एवमेव चवर्गे अपि प्रथमः चकारः यः अस्ति सः अपि तत्र अघोषः, श्वासः, विवारः, अल्पप्राणश्च वर्तते। अतः ककारस्य स्थाने चकारः एव अत्र आयाति। कारणमुक्तमेव, नाम एते बाह्यप्रयत्नाः अनयोः समानाः वर्तन्ते। कथयति? न तु द्वितीयः। एवं खलु? नाम तत्र प्रथमस्य कवर्गीयस्य स्थाने अर्थात् ककारस्य स्थाने प्रथमः चवर्गीयः एव भवति इति भावः। द्वितीयः न भवति। नाम चवर्गे यः द्वितीयः वर्तते, कः? छकारः, सः न भवति। कुतः? कथयति? महाप्राणत्वात् इति। यतोहि सः महाप्राणः वर्तते, कवर्गस्य प्रथमः ककारस्तु अल्पप्राणः वर्तते इति भेदः। कथयति? नापि तृतीयपञ्चमौ, द्वितीयस्तु न भवत्येव, तृतीयपञ्चमौ अपि न भवति, न भवतः। कुतः? प्रयत्नत्वात्, नाम प्रयत्नभेदः वर्तते। तृतीयपञ्चमौ नाम जकारः, ञकारश्च, यद्यपि एतदुभयमपि अल्पप्राणत्वं भजते, परन्तु अल्पप्राणत्वम् एव अत्र द्रष्टव्यं साम्याय इति नास्ति। सर्वेपि बाह्यप्रयत्नाः द्रष्टव्याः इति चेत् घोषसंवारनादप्रयत्नत्वात् एवं रीत्या प्रयत्नभेदः भवति। ककारस्तु अघोषश्वासविवाराल्पप्राणवान् वर्तते। सम्यक् कथयति? नापि चतुर्थः। नाम चतुर्थः कः वर्तते चवर्गे? झकारः। सोऽपि अत्र प्रवृत्तिं नार्हति। कुतः? घोषसंवारनादमहाप्राणप्रयत्नसाम्यत्वात्। एवं किल? नाम घोषसंवारनादमहाप्राणप्रयत्नत्वात्, प्रयत्नसाम्यत्वात् इति न, प्रयत्नत्वात्। अयं महाप्राणः वर्तते, किञ्च घोषः वर्तते, संवारः वर्तते, नादश्चापि वर्तते। ककारस्तु एवं नास्ति, सः तु अघोषः, श्वासः, विवाराल्पप्राणवान् वर्तते इति। कथयति? तथा द्वितीयस्य कवर्गीयस्य द्वितीयः एव च वर्गीयः भवति। एकैकस्य विषये कथयन्नस्ति इति खलु मया उक्तं। तर्हि द्वितीयः कवर्गीयः कः? खकारः इति वर्तते। एवं किल? तत्र द्वितीयः यः वर्तते खकारः, तस्य स्थाने द्वितीयः च वर्गीयः नाम छकारः एव भवति। कुतः? कथयति? अघोषश्वासविवारमहाप्राणप्रयत्नसाम्यात्। तस्य बाह्यप्रयत्नाः एते वर्तन्ते। अघोषः अस्ति, सः श्वासः वर्तते, विवारः वर्तते, महाप्राणश्च वर्तते। सम्यक्। प्रथमस्तु न भवति। नाम खकारस्य कवर्गद्वितीयः यः खकारः, तस्य स्थाने चवर्गप्रथमः चकारस्तु न भवति। तदेव तत्र उच्यते न तु प्रथमः। कुतः? अल्पप्राणत्वात्। अल्पप्राणत्वं तस्य वर्तते अतः। एवं किल? नापि तृतीयपञ्चमौ, नाम चवर्गे विद्यमानः तृतीयः वा पञ्चमो वा अस्य खकारस्य स्थाने भवितुं नार्हति। कुतः? घोषसंवारनादाल्पप्राणप्रयत्नत्वात्। एवं खलु? तस्यापि बाह्यप्रयत्नेषु भेदः वर्तते। तयोः अपि, तस्य इति न, तयोः कयोः? तृतीयपञ्चमयोः। क्व विद्यमानयोः? चवर्गे विद्यमानयोः। नापि चतुर्थः, नाम झकारः चतुर्थः अपि खकारस्य स्थाने न भवति। कुतः? घोषसंवारनादप्रयत्नत्वात् इति।
घोषसंवारनादप्रयत्नाः वर्तन्ते। एकस्य महाप्राणस्य साम्यम् अस्ति चेत् किम् अन्येपि सर्वेपि बाह्यप्रयत्नाः समानाः अपेक्षिताः भवन्ति इति। अग्रे कथयति तथा तृतीयस्य कवर्गीयस्य तृतीयः एव चवर्गीयः भवति इति। तृतीयः यदि कवर्गीयः वर्तते, कः अस्ति सः गकारः, तस्य स्थाने तृतीयः एव चवर्गीयः, कः सः जकारः, स एव भवति, तृतीयः एव चवर्गीयो भवति। कुतः? घोषसंवारनादाल्पप्राणप्रयत्नत्वात्। नाम गकारोऽपि घोषः, संवारः, नादः, अल्पप्राणश्च वर्तते। एवमेव सः एव नाम जकारः अपि घोषः, संवादः, नादः, अल्पप्राणः च वर्तते। अतः उभयोः तत्र साम्यत्वात् क्लेशो न भवति। एवं किल? नाम गकारस्य गकारः एव आगच्छति। गकारस्य स्थाने प्रथमः तु भवितुं नार्हति, नाम चवर्गस्य प्रथमः तु भवितुं नार्हति। कुतः? बाह्यप्रयत्नभेदः वर्तते। एवं किल? अघोषश्वासविवारप्रयत्नत्वात्। एवं खलु? अयं तु तादृशः नास्ति। अस्य तु गकारस्य तु बाह्यप्रयत्नाः घोषसंवारनादाल्पप्राणाः वर्तन्ते। एवं किल? कथयति अतएव द्वितीयोऽपि न, नाम द्वितीयोऽपि न भवति। कुतः? महाप्राणप्रयत्नत्वाच्च। नाम छकारः महाप्राणभूतः वर्तते, अयं गकारस्तु अल्पप्राणभूतः। कथयति नापि चतुर्थः महाप्राणत्वात्, नाम चतुर्थोऽपि न भवति। कुतः? झकारः महाप्राणः वर्तते, गकारः तु अल्पप्राणः वर्तते। नापि पञ्चमोऽपि न भवति। कुतः? घोषसंवारनादाल्पप्राणसाम्ये अपि अनुनासिकतया भेदात्। एवं खलु? नाम घोषसंवारनादाल्पप्राणः एषः कः? ञकारः। अयमपि गकारः अपि घोषसंवादनादाल्पप्राणवान् एव, तथापि न अनुनासिकतया भेदात्। नाम ञकारः अनुनासिकोऽपि वर्तते, अयं गकारः तु अनुनासिको न भवति खलु। अतः एतावद्भेदं पुरस्कृत्य तत्र अयं पञ्चमः ञकारः अपि अस्य गकारस्य स्थाने न भवति, कवर्गतृतीयस्य स्थाने न भवति। इदानीं चतुर्थस्य कवर्गीयस्य स्थाने कः आगच्छेत् तदपि विचारयति। तथा चतुर्थस्य कवर्गीयस्य चतुर्थः एव चवर्गीयः भवति इति। एवं खलु? चतुर्थः कवर्गीयः कः? घकारः। तस्य स्थाने चतुर्थः चवर्गीयः एव भवति। कः सः? झकारः। नाम घकारस्य स्थाने झकारः एव भवति इति। कुतः? कारणं कथयति घोषसंवारनादमहाप्राणप्रयत्नत्वात्। नाम उभयोः बाह्यप्रयत्नाः एते भवन्ति, घोषः, संवारः, नादः, महाप्राणश्च। एवं खलु? कथयति न तु प्रथमः, प्रथमस्तु न भवति। कुतः? अघोषश्वासविवाराल्पप्राणप्रयत्नत्वात्। एवं किल? प्रयत्नभेदः भवति। नापि द्वितीयः। कुतः? कथयति अघोषविवारश्वासप्रयत्नत्वात्। नाम महाप्राणत्वसाम्यं वर्तते, परन्तु अन्ये बाह्यप्रयत्नाः समानाः न वर्तन्ते। अतः कथयति नापि तृतीयपञ्चमौ अल्पप्राणत्वात्। तृतीयः जकारः, पञ्चमः ञकारः चवर्गे, सोऽपि अस्य कवर्गचतुर्थस्य घकारस्य स्थाने भवितुं नार्हति, अथवा तौ अपि नार्हतः। तृतीयपञ्चमौ अपि अस्य स्थाने नागन्तुं शक्नुतः। कथयति पञ्चमस्य तु कवर्गीयस्य, तर्हि नाम एतावता किं ज्ञातं? चतुर्थस्य कवर्गीयस्य स्थाने चतुर्थः एव चवर्गीयः भवति। इदानीं पञ्चमस्य विषये उच्यते। पञ्चमस्य तु कवर्गीयस्य अनुनासिकत्वात् ञकारः एव, तत्र तु ञकारः एव प्रवर्तते।
कुतः अनुनासिकत्वात् साम्यं वर्तते अतः। सम्यक्। नाम उच्चारणस्थानसाम्यम् अपि जातम्, आभ्यन्तरवर्तनसाम्यं तु अस्ति एव। सम्यक्। अग्रे कथयति हकारस्य तु नाम इदानीम् अवशिष्टः हकारः, एवं खलु। एवञ्च कवर्गविषये तु अत्र क्लेशो नास्ति, सामान्यः विषयः। नाम कवर्गचवर्गयोः अत्र यथासङ्ख्यं प्रवृत्तिः भविष्यति, परन्तु यथासङ्ख्यम् इति नियमः अत्र न स्वीक्रियते। कुतः? यतोहि कुहौ सन्ति आहत्य षट्, नाम कवर्गः हकारश्च, एतत् आहत्य षट् भवन्ति इति। सम्यक्। चवर्गस्थाः तु पञ्च एव वर्तन्ते इति भेदः तत्र कारणं भवति। अग्रे कथयति हकारस्य तु घोषसंवारनादमहाप्राणवतः तादृशः वर्गचतुर्थः एव झकारः इति विवेकः। एवं खलु। हकारस्य बाह्यप्रयत्नाः के? घोषसंवारनादमहाप्राणाः। चवर्गे विद्यमानः झकारः तादृशः अस्ति, घोषसंवारनादमहाप्राणवान् वर्तते। अतः हकारस्य स्थाने झकारः। अतः इतः परं कुहोश्चुः इत्यस्य विषये अयं विषयः बुद्धौ दृढतया स्थापनीयः। कवर्गस्य स्थाने चवर्गः तु यथासङ्ख्यं, परन्तु हकारस्य स्थाने तु चवर्गचतुर्थः महाप्राणः झकारः एव भवति बाह्यप्रयत्नसाम्यात्। यद्यपि यथासङ्ख्यनियमः अत्र न प्रवर्तते, तथापि कवर्गचवर्गयोः सन्दर्भे यथासङ्ख्यनियमः सारल्यदृष्ट्या अस्माभिः वक्तुं शक्यः। सम्यक्। एवञ्च हकारस्य स्थाने सर्वदा अग्रे झकारः एव, अपि च तस्य कवर्गस्य स्थाने सः चवर्गीयः च भविष्यति इति स्मर्तव्यं। यतोहि बहुषु स्थलेषु तत्र कुहोश्चुः इत्यस्य प्रवृत्तिः अस्माभिः अग्रे कर्तव्या वर्तते, यत्र अभ्यासे विद्यमानः अयं कवर्गः अयञ्च हकारः अस्माभिः अवलोकितः भविष्यति अग्रिमेषु उदाहरणेषु। समीचीनम्। अग्रे कथयति प्रकृते तु नाम प्रकृते अस्माकं सविधे का स्थितिः उपलब्धः वर्तते, क्व अस्माभिः इदं सूत्रमारब्धं वर्तते, क कृ ए अर्थात् एधां क कृ ए इत्यवस्थायां कथयति इति स्थिते अभ्यासककारस्य चकारे नाम अभ्यासस्य यः ककारः वर्तते तस्य स्थाने चकारत्वम् अत्र विधीयते। सम्यक्। ऋकारस्य यणिरेफः नाम अभ्यासककारस्य चकारः भवति कोहोश्चुः इत्यनेन। तर्हि का स्थितिः लभ्यते? एधां च कृ ए। ऋवर्णः यः वर्तते कृ इत्यत्र, तस्य ऋवर्णस्य स्थाने इको यणचि इत्यनेन यण क्रियते, रेफः आयाति। एधाञ्च कृ ए एधाञ्चक्रे कथयति तदाह एधाञ्चक्रे इति मूले वयं पश्यन्तः स्मः। एधाञ्चक्रे इति रूपं तत्र सिद्धं भवति। एवं किल? कोऽर्थः एधाञ्चक्रे इति क्रियापदेन एतावता किम् अवगतं? कथयति एककर्तृका भूतानद्यतनपरोक्षा वृद्धिरूपा क्रिया इत्यर्थः। एवं किल? एकः एव कर्ता यस्याः क्रियायाः तादृशी एककर्तृका क्रिया, सापि कीदृशी? भूत अनद्यतनपरोक्षा। एवं खलु? नाम अनद्यतनभूते सा क्रिया जाता स्यात्, यतोहि परोक्षे लिट् इति उक्तं खलु। परोक्षा अपि सा स्यात्, वृद्धिरूपा क्रिया इति। एवं किल? नाम तत्र एध् इति एकः धातुः, कृ इति अपरः धातुः इति तत्र
धातुद्वयसंज्ञ धातुद्वय श्रवणेन अर्थद्वयस्य उपस्थितिः भवति इति तु नावगन्तव्यम्। एवं खलु अत्र एककर्तृका परोक्षा वृद्धिरूपा क्रिया, नाम वृद्धिः वर्धनं, सामान्येन वर्धनम् एव अत्र अवगन्तव्यम् इति भावः। एवं खलु, यतोहि कृधातोः एदधातोः च प्रकृते अभेदेन अन्वयः सम्बन्धः वर्तते इति अस्माभिः पूर्वं पठितमेव। समीचीनम्। इति एतावता श्रमेण एधाञ्चक्रे इत्यस्य रूपस्य निर्माणं भवति। यद्यपि तदेव सूत्राणि बुद्धौ सन्ति, सिद्धान्ताश्च बुद्धौ यदि वर्तन्ते तर्हि नूनमेव अत्रत्यः विषयः सरलतया अपि अवगन्तुं शक्यः। तदनन्तरम् एधाञ्चक्राते इति अग्रिमं रूपम् अत्र साध्यते, नाम लिट्लकारस्य प्रथमपुरुषस्य द्विवचनस्य रूपं। व्याख्याता कथयति, क्रियः लिटः आतामि टेरे त्वम्। एवं किल, तदेव एधाङ्कृ लिट् एतावती स्थितिः तु सर्वत्रापि लिटि भविष्यत्येव क्रियः अनुप्रयोगसन्दर्भे। सम्यक्। आं, तर्हि एधाङ्कृ लिट्, तर्हि तत्र लिटः आतामि नाम प्रथमपुरुषस्य द्विवचनविवक्षायाम् आताम् इति प्रत्ययः विधीयते। एधाङ्कृ आताम्। आम्, अत्र एकम् अवधानम् इतोपि कुर्मः। प्राक्तनप्रयोगे अथवा सर्वत्रापि येषु रूपेषु एधाञ्चक्रे इति मूले भवन्तः रूपं पश्यन्तः सन्ति खलु। एवमेव अत्र क्वचित् एधाञ्चक्रे नाम अनुस्वारः न श्रूयते, परसवर्णत्वेन ञकारः श्रूयते। एवं किल, तर्हि अत्र बहवः एवं शङ्कन्ते अथवा संशेरते, नाम संशयं कुर्वन्ति, किं भोः अनुस्वारयुक्तं रूपम् अत्र शुद्धं वा अथवा परसवर्णयुक्तं रूपम् अत्र शुद्धम् अस्ति वा इति। चेत् उभयथापि अत्र रूपं भवितुम् अर्हति। यतोहि एधाम् इत्यस्य पदत्वम् अस्ति, अव्ययत्वं स्वीकुर्मः यदि तदापि पदत्वम् अस्ति, अनव्ययत्वं यदि स्वीकुर्मः तदापि पदत्वम् अस्ति एव इति पूर्वं प्रतिपादितं खलु। लिटं प्रत्ययलक्षणत्वेन तत्र समाश्रित्य कृद्भूतं लिटं, ततः स्वाविभक्त्युत्पत्तौ तत्र तस्य पदत्वं स्वीक्रियते एव। अतः वापदान्तस्य इत्यनेन विकल्पेन परसवर्णत्वम् अत्र वक्तव्यम्। अतः परसवर्णत्वं यस्मिन् पक्षे भवति तस्मिन् पक्षे ञकारः एव तत्र एधाञ्चक्रे इत्यत्र श्रूयेत। अनुस्वारपक्षे तु अनुस्वारस्य एव श्रवणेन एधाञ्चक्रे इत्येव तत्र श्रवणं भवति इति भावः। सम्यक्। कथयति, क्रियः लिटः आतामि टेरे त्वम् इति। नाम द्विवचने वयं पृष्टाः स्मः। तर्हि का स्थितिः जाता, एधाङ्कृ आताम्। कथयति, द्विर्वचने चि इति यणि निषिद्धे, नाम कृ आताम् इत्यवस्थायां कृ इत्यत्र ऋवर्णस्य स्थाने यण् न भवति। यणि निषिद्धे कृ इत्यस्य द्वित्वे उरदत्वं, नाम कृ इत्यस्य द्वित्वं भवति। एधां कृ कृ ए। सम्यक्। हलादिशेषः एधां नैव उरदत्वमादौ उक्तं खलु। आम्, तर्हि उरदत्वं नाम उरत् इत्यनेन का स्थितिः लभ्यते, एधां कर् कृ आताम् ए इति न आताम् इति। हलादिशेषः एधां ककृ आतां चर्त्वम् अर्थात् गोहोश्चुः इत्यनेन एधां चकृ आतां यण् एधां
एवं खलु। एधां च कृ आताम्, एधां चक्राताम्, एवं किल। अत्र टित आत्मनेपदानां टेरे एत्वं पूर्वमेव कृतं क्रियः लिटः आतामि टेरेत्वम् इत्युक्तं खलु। अतः आताम् इत्यत्र यः आम् इति वर्तते टिभागः तस्य एत्वं भवति। एधाञ्चक्रे, एधाञ्चक्र एधाञ्चक्रे क्षन्तव्यः। आताम् इति अस्ति खलु, एधाञ्चक्राताम् इति जातं किल। एधाञ्चक्राते इति, नाम आताम् इत्यत्र यः आम् तस्य एत्वं, तच्च पूर्वमेव सम्पाद्यं। द्वित्वादिकं यदा क्रियते ततः पूर्वमेव। अतः व्याख्यात्र आदौ एव उक्तं क्रियः लिटः आतामि टेरेत्वम् इति, एवं किल। अतः प्रकृते एधाञ्चक्राते इति रूपं तत्र सिद्धं भवति। समीचीनम्। अग्रे उच्यते न च आताम् इत्यस्य द्वित्वनिमित्तत्वे अपि आकारस्य अचः द्वित्वनिमित्तत्वाभावात् कथमिह दुर्वचने इति यणनिषेधः इति वाच्यम्। इदानीं कश्चन विषयः अत्र चर्च्यमानः वर्तते। यणि सति एधाञ्चक्राते इति रूपं तु सिद्धं, सैद्धान्तिकी चर्चा काचित् क्रियमाणा वर्तते। पश्यन्तु किमुच्यते। न च आताम् इत्यस्य द्वित्वनिमित्तत्वे अपि, द्वित्वनिमित्तत्वं वर्तते कस्य, आताम् इत्येतस्य। द्वित्वं केन क्रियते? लिटितः इत्यनेन। लिट्कः, अयम् आतामपि लिडेव किल। कथयति द्वित्वनिमित्तत्वे अपि आकारस्य अचः, नाम आतामि विद्यमानः यः आकारः वर्तते अज्रूपः, तस्य द्वित्वनिमित्तत्वाभावात्, नाम तस्य द्वित्वनिमित्तत्वं नास्ति इति कारणात्। यतोहि द्वित्वनिमित्तं कस्य वर्तते? सम्पूर्णस्य आताम् इत्यस्य द्वित्वनिमित्तत्वं वर्तते। यतोहि सम्पूर्णः समग्रः आतां तत्र लिट्त्वं भजते, न तु तस्य एकदेशः आ इति, एवं खलु। तर्हि तत्र उच्यते आकारस्य अचः द्वित्वनिमित्तत्वाभावात् कथमिह दुर्वचने च इति यणनिषेधः। तर्हि द्वित्वनिमित्ते अचिपरे अच आदेशः न स्यात् इति कथं वा उच्यते? एवं किल। कथयति कथमिह दुर्वचने च इति यणनिषेधः इति वाच्यं। नाम तर्हि नाम दुर्वचने च इत्यनेन यण, नाम द्वित्वात् पूर्वं यणः निषेधः कथम् अत्र प्रवर्तेत वा न वा? कथयति साक्षाद् वा, तस्य समाधानमुच्यते अधुना, अग्रे पश्यन्तु। साक्षाद् वा समुदायघटकतया वा द्वित्वप्रयोजकस्य एव द्वित्वनिमित्तत्वेन विवक्षितत्वादिति भावः। नाम सः अच् नाम द्वित्वनिमित्ततया यः अच् वर्तते सः साक्षात् अज्रूपः वा भवतु, यथा तस्थाने एष् इति आदेशानन्तरम् ए इति साक्षात् अजेव तत्र लभ्यते। अथवा समुदायघटकः सः अज् वा भवतु, यथा आताम् इति समुदायस्य एकः घटकः, नाम एकः अवयवः वर्तते आ इति, सः वा भवतु, उभयथापि अत्र गृहीष्यते इति भावः। अतः नाम स्वयं साक्षात् अच् वा भवतु अथवा अथवा समुदायस्य कश्चन भागविशेषः अच् वा भवतु, उभयथापि अत्र अचः ग्रहणं करिष्यते एव। अतः द्विर्वचनेचि इति प्रवर्तते एव। द्विर्वचनेचि इत्यस्य च प्रवृत्त्या तत्र यण् आदौ न भवति, परन्तु द्वित्वमेव आदौ भवति इति भावः। समीचीनम्।
इत्यस्ति अत्र कश्चन विशेषः सैद्धान्तिकः यः विचारितः। यद्यपि मूले अयं विषयः न उक्तः तथापि नावगन्तुं शक्यते इत्यपि नास्ति, अवगन्तुं नूनमेव शक्यते, यतोहि तत्र एतत् सम्बद्धाः सर्वेपि विषयाः पूर्वम् अस्माभिः सुपठिताः एव, अतः समीचीनं। ततः बहुवचने अत्र क्रियापदं वर्तते एधान् चक्रिरे इति। व्याख्याता कथयति झस्य इरेच् नाम एधान् चक्र नैव एधान् कृ लिट् एतावान् नैव एधां कृ सत्यम् एधां कृ लिट् एतावान् विशेषः एतावती प्रक्रिया तु सर्वत्र समाना एव। लिटः स्थाने अत्र प्रथमपुरुषस्य बहुवचनविवक्षायां झ प्रत्ययः, तर्हि किं का स्थितिः लभ्यते? एधां कृ झ तस्य स्थाने इरेच् इति आदेशः, कस्य स्थाने? झ इत्यस्य स्थाने। का स्थितिः लभ्यते? एधां कृ इरे इति स्थितिः लभ्यते। ततः अग्रे कथयति कृ इत्यस्य द्वित्वादिपूर्ववत् इति। एवं खलु? नाम एधां कृ कृ ए क्षन्तव्य एधां कृ कृ इरे एधां उरुदत्वम् एधां कर्कृ इरे एवं किल। तदनन्तरं हलादिशेषः एधां ककृ इरे कुहोश्चुः एधां चक्र इरे एधां चक्र इरे इत्यवस्थायां यण् ऋवर्णस्य रेफः एधां चक्र इरे एधां चक्रिरे इति रूपं तत्र सिद्धं भवति। एवं किल। एवञ्च एधां चक्रे एधां चक्राते एधां चक्रिरे इति प्रथमपुरुषस्य सिद्धिः अस्माभिः कृता त्रिषु वचनेषु। अपि च क्रियः अनुप्रयोगविषये इदं सर्वमपि अस्माभिः विचार्यमाणं वर्तते इत्यपि न विस्मर्तव्यम्। समीचीनं। ततः अग्रे उच्यते अथ लिटि थासः से भावे। नाम मध्यमपुरुषस्य विषयः अधुना आरब्धः। एवं किल। एधां कृ लिट् एधां कृ थास् नाम मध्यमपुरुषस्य एकवचनस्य विवक्षायां लिटः स्थाने थास् इति आदेशः भवति। एधां कृ थास् कथयति थासः से भावे नाम थास् इत्यस्य स्थाने से इति आदेशः भवति। एधां कृ से कथयति कृ इत्यस्य द्वित्वादौ आदिशब्देन तदेव उरुदत्वम् इत्यादिकं सर्वम् अवगन्तव्यं। कथं प्रक्रिया? एधां कृ से एधां कृ कृ से एधां कर्कृ से एधां ककृ से एधां च कृ से एवं खलु। तत् कथयन्नस्ति द्वित्वादौ एधां चक्र से इति स्थिते एवं खलु। किं कथयति आर्धधातुकस्य इडबलादेः इति इडागमे प्राप्ते इति। नाम एधां चक्र से इत्यवस्थायां से इति वलादिः वर्तते, आर्धधातुकसंज्ञकोऽपि वर्तते। लिट् च इत्यनेन लिटः आर्धधातुकसंज्ञा क्रियते। अतः सम्यक् कथयति इति स्थिते आर्धधातुकस्य इडबलादेः इति इडागमे नाम तस्य इडागमः भवति। इडागमः यदि स्यात् तर्हि इष्टं रूपं यद् वर्तते किम् एधां
चकृषे इति न लभ्येत। तर्हि किं लभ्येत? एधान् च कृ इषे इत्यवस्थायां यण स्यात्। एधान् च कृ इषे, एधान् चकृषे, एवं खलु? एधान् चकृषे इति, एधां चकृषे इति अनिष्टं रूपं लब्धं स्यात्। अतः इडागमः अत्र प्राप्तः अस्ति। सः यथा न प्राप्तः भवेत् तदर्थं तत्र अस्माभिः तस्य निषेधाय अग्रे वचनं पठनीयं वर्तते, नाम सूत्रं पठनीयं वर्तते। तच्च सूत्रं भवति एवम्। व्याख्याता तत्र इङ्गितं करोति एकाच उपदेशेनुदात्तात्। मूले च तत् सूत्रं पठितमेव, एकाच उपदेशेनुदात्तात् इति। महती काचित् व्यवस्था धातूनां विषये एतत् सूत्रपठनेन अस्माभिः ज्ञातव्या वर्तते। एवं खलु? कस्मात् धातोः परतः विद्यमानस्य बलादेः आर्धधातुकस्य इडागमः कर्तव्यः, कस्माच्च धातोः परतः विद्यमानस्य बलादेः आर्धधातुकस्य इडागमः न कर्तव्यः इत्येतस्मिन् विषये अत्र ज्ञेयं वर्तते। सम्यक्। अतः तत्र सूत्रस्य आदौ पदपरिचयं प्राप्नुमः। एकाचः इति, एकाच् इति शब्दस्य पञ्चमी विभक्तेः एकवचनं भवति। अत्र कः विग्रहः वर्तते इत्यपि वक्ष्यते अग्रे। व्याख्यात्रा अपि स्वयं वक्ष्यते। उपदेशे, उपदेशे इत्यत्र सप्तमी विभक्तिः भवति, एकवचनं च भवति। अनुदात्तात् इति तत्र पञ्चमी विभक्तेः एकवचनान्तं भवति। सम्यक्। तत्र अनुदात्तात् नाम एकाचः अनुदात्तात् इत्यत्र उभयत्रापि विग्रहः ज्ञेयः। एकः अच् यस्मिन् सः एकाच्, तस्य एकाचः। एवं किल? न उदात्तः अनुदात्तः, एवं किल? तत्र तस्मात् अनुदात्तात् इति, एवं किल? अनुदात्तात् अस्तु। अत्र विभक्तिभेदः अस्ति वा न वा, अथवा मिथः विशेष्यविशेषणत्वम् अस्ति वा इति द्रष्टव्यम् अस्ति। नाम एकाचः अनुदात्तात् इत्यनयोः यदि तु उभयोः विशेष्यविशेषणत्वं वर्तते तर्हि तु समाना एव विभक्तिः अत्र भवेत्, परन्तु समाना विभक्तिः नास्ति। एकाचः इत्यत्र षष्ठी विभक्तिः वर्तते, अनुदात्तात् इत्यत्र तु साक्षात् पञ्चमी श्रूयमाणा एव अस्ति। पश्यामः कः विशेषः अथवा कः सम्यक् पक्षः अत्र वर्तते विभक्तिनिर्णयविषये। व्याख्याता कथयति ऋत इद्धातोः इत्यतः धातोः इत्यनुवर्तते, तस्मात् धातोः इत्यस्य अनुवर्तनं भवति। नेड् वशीकृति इत्यतः नेति च, नाम नेड् वशीकृति इत्यस्मात् न इत्यस्यापि अनुवर्तनं भवति। तदाह उपदेशे यो धातुः एकाच् इति, नाम सूत्रार्थं कथयति। कः सूत्रार्थः? के च अत्र अन्ये विशेषाः वर्तन्ते, तान् विशेषान् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियमाणः अस्माभिः वर्तते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिः हृदिवं
तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च भुवादिप्रकरणस्यास्य अस्माकं क्रमे 40तमः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।